या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम् हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम् वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। सर्वेषां स्वागतं करोमि। इति दृश्यते हम सम्प्रति रघुवंशस्य प्रथमसर्गस्य अध्ययनम् अस्माभिः क्रियमाणमस्ति। एतावत्पर्यन्तं 83 श्लोकानाम् अध्ययनम् अस्माभिः समाप्तम्। गतवर्गे वयं 3 श्लोकान् अधीतवन्तः। तस्मिन् तेषु श्लोकेषु वसिष्ठः दिलीपम् उपदिशति। सुतान्तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुघा हि सा। सुरभिः अस्मिन् समये न प्राप्यते, सा पातालम् अधितिष्ठति। अनेन तस्याः सुतां नन्दिनीं सुरभेः प्रतिनिधिं कृत्वा ताम् आराधय। सा अपि कामदुघा अस्ति। यदा सा सन्तुष्टा भवति तव मनोरथान् अपि पूरयति इति वसिष्ठः दिलीपम् आदिशति। यथा एवं सम्भाषणं प्रवर्तते तस्मिन्नेव समये नन्दिनी वनात् प्रत्यागता। इति वादीन एवास्य होतुराहुतिसाधनम् अनिन्द्यानन्दिनी नाम धेनुराववृते वनात्। यथा वसिष्ठः दिलीपम् एवं कथयन् आसीत् तस्मिन् एव समये होतुः इत्युक्ते वसिष्ठस्य आहुतिसाधनं या पदार्थी अस्ति सा एव वनात् प्रत्यागता। अनिन्द्या सा देशे प्रशंसनीया, तस्या निंदा न करणीया, तादृशी सा वनात् प्रत्यागता। नंदिनी नाम आववृते वनात् धेनुः, नवप्रसूता गोः धेनुः वनात् प्रत्यागता इति वर्णयति कविः। इदानीं नन्दिन्याः वर्णनं कविना क्रियते। कथम् अस्ति? ललाटोदयमाभुग्नं पल्लवस्निग्धपाटला बिभ्रति श्वेतरोमाङ्कं सन्ध्येव शशिनं नवम्। यथा सन्ध्या शशिनं नवं शशिनं धारयन्ती शोभते तादृशमेव नन्दिनी अपि स्वस्य भालप्रदेशे श्वेतरोमणाम् ईषत् वक्रं चिह्नं धारयन्ती शोभते इति कविना लिखितमस्ति अत्र। पल्लवस्निग्धपाटला, तस्याः वर्ण कथम् आसीत्? पल्लव, यथा नूतनपत्राणि जायन्ते तस्मिन् समये स्निग्धानि ते भवन्ति। स्निग्धानि इत्युक्ते स्मूथ भवन्ति। पुनश्च पाटलवर्णयुक्ता सा अपि अस्ति। अनेन तस्याः सादृश्यं सन्ध्यया सह क्रियते कविना। यथा सन्ध्या नूतनं नवं शशिनं द्वितीया तिथौ चन्द्रः यथा
दृश्यते क्रिसेंट मून यथा दृश्यते तेनैव सन्ध्या शोभायमाना भवति तादृशमेव इयं नन्दिनी अपि स्वस्याः भालप्रदेशे रोम्णां चिह्नं धारयन्ती शोभायमाना अस्ति इति कविः वदति। इदानीम् अत्र वयं श्लोकत्रयं स्वीकुर्मः, अनन्तरं समयः भवति चेत् ततोत्तरं श्लोकं पश्यामः। अहं शेर् कर्तुं प्रभवामि। दृश्यते इति मन्ये। तथा आं धेनोः, महोदय। अस्तु, धेनोः एवं वर्णनं कविना क्रियते। इदानीं कीदृशी सा भुवङ्कोष्णेन कुण्डोध्नी मेध्येनावभृतादपि प्रस्नवेनाभिवर्षन्ती वत्सालोकप्रवर्तिना। भुवङ्कोष्णेन कुण्डोध्नी मेध्येनावभृतादपि प्रस्नवेनाभिवर्षन्ती वत्सालोकप्रवर्तिना। भुवङ्कोष्णेन कुण्डोध्नी मेध्येनावभृतादपि प्रस्नवेनाभिवर्षन्ती वत्सालोकप्रवर्तिना। यथा नन्दिनी वनम् आश्रमं प्रविष्टवती तस्मिन् समये तस्मिन् बद्धः वत्सः स्वस्य वत्सः सा दृष्टवती। तस्यां वत्से दृश्यमाणे सति किं जातम्? स्वस्यैव तस्याः स्तनेभ्यः क्षीरस्य प्रवाह आरम्भः जातः। स्वस्यैव दोहनस्य अपि आवश्यकता न वर्तते। स्वस्यैव यथा स वत्सम् आलोकितवती तस्मिन्नेव समये स्वतः क्षीरस्य प्रवाह आरम्भः अभवत्। तेन मेध्येन इत्युक्ते पवित्रेण, प्रश्नवेन इत्युक्ते अभिषिञ्चनेन, अवभृथ इत्युक्ते यथा प्रधान किमपि यागं कुर्मः, प्रधान पूजाकर्मम् अस्ति, तेषु अस्माभिः निश्चयेन दोषाः कृताः, यथा तेषां निवारणं कर्तुम् एक लघुयागं क्रियते। यागस्य अनन्तरं एकः स्नानमपि क्रियते। तत् स्नानं बहु पवित्रम् इति उच्यते। तस्मात् स्नानात् अपि सा पवित्रं, तस्य प्रस्नवम् इत्युक्ते क्षीरं तस्मात् अपि पवित्रम् इति कविः वदति। तेन क्षीरेण, पवित्रेण क्षीरेण, कोष्णेन ईषत् उष्णेन, यथा स्तनात् क्षीरः दोहनं भवति, क्षीरस्य दोहनं भवति, किञ्चित् उष्णः भवति। अस्तु चेत् तादृशेन क्षीरेण भुवम् अभिवर्षन्ति। भुवम् इत्युक्ते भूमिम् अभिषिञ्चति, तस्य वर्षां कुर्वन्ति सा नन्दिनी वनात् प्रत्यागता। भुवङ्कोष्णेन कुण्डोध्नी। कुण्डोध्नी पुनः एकं बहु विशिष्टं विशेषणं दीयते कविना। कोष्णेन कुण्डोध्नी, कुण्डम् इव उदः यस्याः सा, कुण्डम् इव उदः, उदः स्तनप्रदेशः, उदः यस्याः सा कुण्डोध्नी। सा कीदृशी? सा कुण्डोध्नी यदा सा स्वस्याः वत्सं दृष्टवती तस्मिन्नेव समये विना दोहनं तस्याः स्तनेभ्यः क्षीरस्य प्रवाहः आरम्भः जातः इति। तेन प्रवाहेन, तेन क्षीरेण पृथ्वीम् अपि अभिषिञ्चति, प्रवाहे अभिवर्षन्ति, पवित्री कृत्य सा वनात् प्रत्यागता इति कविः वर्णयति अत्र। एकवारम् अहं श्लोकं वदामि, कोऽपि अनुवर्तितुम् इच्छति चेत् कृपया हस्तम् उन्नयतु। मया सह एकवारं द्विवारं वा
भवानी महोदय, कृपया वीडियो उद्घाटयतु। नमस्ते, अन्म्यूट् भवतु कृपया। अहं वदामि, अनन्तरं भवान् अपि वदतु, अनुवर्ततु। भुवं कोष्णेन कुण्डोऽध्नि। भुवं कोष्णेन कुण्डोऽध्नि। द्विवारं। भुवं कोष्णेन कुण्डोऽध्नि। मेध्येनावभृतादपि। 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 भुवं कोष्णेन कुण्डोऽध्नि। मेध्येनावभृतादपि। भुवं कोष्णेन कुण्डोऽध्नि। मेध्येनावभृतादपि। भुवं कोष्णेन कुण्डोऽध्नि। मेध्येनावभृतादपि। प्रश्नवेनाभिवर्षन्ति। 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 वत्साल हाँ, वदतु हम्म। वदतु। प्रश्नवेनाभिवर्षन्ति। वत्सालोकप्रवर्तिना। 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 वत्स आलोक प्रवर्तिना। वत्सालोक प्रवर्तिना। प्रश्नवेनाभिवर्षन्ति। वत्सालोक प्रवर्तिना। प्रश्नवेनाभिवर्षन्ति। वत्सालोकप्रवर्तिना। संपूर्ण श्लोकं वदतु एकवारम्। भुवं कोष्णेन कुण्डोऽध्नि। मेध्येनावभृतादपि। प्रश्नवेनाभिवर्षन्ति। वत्सालोकप्रवर्तिना। उत्तमम्। यदा केनापि पृष्टं स्तन प्रदेशः, मया उक्तं स्तनेभ्यः, केन कारणेन स्तनेभ्यः अस्माकं यथा गोः अस्ति चेत् चत्वारः स्तनानि सन्ति। एतेन कारणेन मया उक्तं स्तनेभ्यः। वदामि। वदतु भगिनि। भुवं कोष्णेन कुण्डोऽग्नि। ध्नि नास्ति, ध्नि धकार। मोद्योऽग्नि। कुण्डोऽध्नि। कुण्डोऽग्नि मेध्येनावभृतादपि। प्रस्रवेणाभिवर्षन्ति। वत्सालोकप्रवर्तिना। उत्तमम्। अन्य कोऽपि वक्तुम् इच्छति वा? अहं वदामि। वीडियो उद्घाट्य वदतु। भुवं कोष्णेन कुण्डोऽध्नि। मेध्यो नावभृतादपि। पुनः एकवारं। भुवं कोष्णेन कुण्डोऽध्नि। धकार कुण्डोऽध्नि। मेध्येनावभृतादपि। भृतादपि। उभृतादपि। प्रश्नवेनाभिवर्षन्ति। वत्सालोकप्रवर्तिना। उत्तमम्। अहं वदामि। वदतु भगिनि। भुवं कोष्णेन कुण्डोऽध्नि। मेध्येनावभृतादपि। प्रस्रवेणाभिवर्षन्ति। वत्सालोकप्रवर्तिना। भुवं कोष्णेन। भुवं कोष्णेन, न तु भुवं। भुवं कोष्णेन कुण्डोऽध्नि। मेध्येनावभृतादपि। प्रस्रव नास्ति, प्रश्नव। प्रश्नवेनाभिवर्षन्ति। वत्सालोकप्रवर्तिना। उत्तमम्। अस्तु, पदच्छेदः भवान् करोति वा? भवान् एव करोतु पदच्छेदः। भुवं कोष्णेन कुण्डोऽध्नि। कुण्डोऽध्नि मेध्येन अवभृतात् अपि। प्रस्रवेण
प्रश्नवेन प्रस्रवेण अभिवर्षन्ति वत्स आलोक प्रवर्तिना। हाँ, समस्त पदमस्ति वत्सालोक प्रवर्तिना, परन्तु तस्य समन्वयः कथं भवति? वत्स आलोक प्रवर्तिना। सन्धिपदी वदति वा? सन्धिविषये वदति वा महोदय? अस्तु। भुवम् अनुस्वार सन्धि कुण्डोद्नि कुण्डोद्रि कुण्डोद्नि न न जानामि। मेद्येन अवभृतात् अपि अनयोः मध्ये सवर्ण दीर्घ सन्धि तथा जस्व सन्धि। हम्म। प्रस्रवेण अभिवर्षन्ति सवर्ण दीर्घ सन्धि। वत्सालोक प्रवर्तिना सवर्ण दीर्घ सन्धि। कयोः मध्ये, कयोः वर्णयोः मध्ये सन्धि अस्ति अत्र? कयोः वर्ण कयोः वर्णयोः मध्ये वत्सालोक इति भवान् उक्तवान् खलु? सन्धि अस्ति सवर्णदीर्घ। कयोः वर्णयोः मध्ये? अ अधिकम अ वत्स अधिकम आलोक। अधिकम आ। उत्तमम् उत्तमं महोदय, धन्यवादः। अत्र पश्यतु, भुवं कोष्णेन कुण्डोध्नी मेध्येन अवभृतात् अपि प्रस्नवेन अभिवर्षन्ति वत्सालोकप्रवर्तिना। वत्सालोकप्रवर्तिना इति समस्तपदमस्ति। सन्धिः मेध्येन अधिकम् अवभृतात्, सवर्णदीर्घसन्धि। अनयोः नकार अकार मध्ये सवर्ण अकार अस्ति, अनन्तरं पुनः अकार अस्ति। मेध्येन अवभृतादपि सवर्णदीर्घसन्धि। अवभृतात् अधिकम् अपि जष्ट्वसन्धि। प्रश्नवेन अधिकम् अभिवर्षन्ति सवर्णदीर्घसन्धि। महोदय, एक प्रश्न। कुण्डोध्नि कुण्डा उद्नि इति आगच्छति वा? न न, कुण्डम् इव उदः यस्याः सा इति तस्य समस्तपदमस्ति। अनन्तरं स्त्रीप्रत्ययस्य योजनेन कुण्डोध्नि इति नाम इति शब्दं निष्पद्यते। कुण्ड अर्थं किम्? कुण्ड इत्युक्ते दीर्घं घटं, दीर्घः घटः, घटः इव। Like what he was trying to say, the udder, the cow's udder was like a big pot. Okay. As it was filled with a milk, so much of milk, so was about to rush out by. So just it is bahurvihi or karmadharaya? Na, bahuvrihi. Kundodhni kundam iva udaha yasyaha sa. Okay. So we are not even not only describing the udaha. So kundodhna. So yeah. So who is Anyapada vishesh. Yes, who is having that type of udaha? Okay. धन्यवादः। भुवं कोष्णेन कुण्डोध्नि मेध्येनावभृतादपि प्रस्नवेनाभिवर्षन्ति मे वत्सालोकप्रवर्तिना। कुण्डेन समानम् आपीनं धृतवती नन्दिनी स्वस्य वत्सं दृष्ट्वा यज्ञान्तस्नानादपि श्रेष्ठं स्वस्य दुग्धं स्रवन्ती भूमिं सिञ्चन्ती वनात् प्रत्यागता। वत्सालोकप्रवर्तिना, यथा सा स्वस्याः वत्सं दृष्टवती तस्मिन्नेव समये तस्मात् अथवा तस्याः स्तनेभ्यः क्षीरस्य प्रवाहः स्वतः आरम्भः जातः। पुनः तेन प्रस्नवेन इत्युक्ते क्षीरस्य प्रस्नवेन, कीदृशः स प्रस्नवः अस्ति? क्षीरम् इत्युक्ते अवभृतादपि मेध्येन, अवभृतात् यज्ञस्नानात् अनन्तरं तादृशम् अपि अस्ति चेत् तस्मात् अपि पवित्रतरः तस्य क्षीरमस्ति। तेन प्रस्नवेन पुनः कीदृशेन? पोषणेन, ईषत् उष्णेन, किञ्चित् उष्णेन
क्षीरेण भूमिम् अभिवर्षन्ति अभिषिञ्चन्ति तस्य वर्षम् अभिवर्षां कुर्वन्ति सा वनात् प्रत्यागता इति अस्य अर्थः। वनात् आगच्छन्ति पीवर आपिनधारिणी नन्दिनी स्तन्यपानाय आतुरं तदीयां वत्सम् आलोक्य स्वतः एव ईषतुष्णं दुग्धनिष्यन्दनेन निष्यन्दनम् इत्युक्ते प्रश्नवम् तपोवन भूमिम् आर्द्रां कुर्वती प्रविष्टा। वनात् आगच्छन्ति पीवर आपिनधारिणी नन्दिनी स्तन्यपानाय आतुरं तदीयां वत्सम् आलोक्य स्वतः एव ईषत् उष्णं दुग्धनिष्यन्दनेन तपोवन भूमिम् आर्द्रां कुर्वती प्रविष्टा। अवगन्तुं शक्यन्ते वा? अर्थः शक्यते? सर्वे अवगन्तुं शक्नुवन्ति वा? what is सन्देहः? pivara apina? पीवरा इस् आपिना इत्युक्ते स्तनप्रदेशः and pivara is a huge, I mean a huge udder. Apina is something स्थूलः यतोहि तस्मिन् क्षीरः अपि बिभ्रति। यदि यथा क्षीरः अधिकः जातः स्तनप्रदेशः अपि दीर्घः जातः। अनेन तस्याः स्तनप्रदेशः कुण्डम् इव उदः। कुण्डम् इत्युक्ते किञ्चित् बृहत् घटः तादृशं तस्य उदः आसीत् इति दृश्यते। कविना वर्णितम्। With a large udder and drenching the earth with a stream of tepid milk, which flowed at the site of her calf, and which was more sanctifying than even the ablution performed at the conclusion of a sacrifice. Avabhrutat snanat api medhyena pavitrena. So it was more pavitra or more purifying than even the bath performed after the yajna, after the sacrifice here. So अस्मिन् सन्देहः अस्ति वा? अस्तु, अन्वयार्थं पश्यामः। कोष्णेन किञ्चित् उष्णेन ईषत् उष्णेन लिटिल बिट टैपिड अवभृतात् अपि यज्ञाङ्गभूतात् अवभृतस्नानात् अपि. So this is avabhruta is a small yaga which is performed as a part of the original yajna, right? The main pradhan yagnam यथा यज्ञं क्रियते चेत् अस्माकं दोषाः निश्चयेन भवेयुः। तान् दोषान् परिहर्तुम् एतत् लघुयागं क्रियते। लघुयागात् अनन्तरम् एकं स्नानम् अपि क्रियते। तत् स्नानं बहु पवित्रम् इति मन्यते। तस्मात् स्नानात् अपि पवित्रतरम् इति क्षीरम्, नन्दिन्याः क्षीरमस्ति इति कविः वदति अत्र। मेध्येन पवित्रेण वत्सा लोक प्रवर्तिना सुतस्य आलोकेन प्रदर्शनेन प्रवहता। अत्र किं भवति, यथा नन्दिनी अस्ति चेत् प्रभाते यदा वयं भविष्यत्काले द्वितीयसर्गस्य अध्ययनं कुर्मः, यथा ये जनाः कोविड स्तरे द्वितीयसर्गस्य अध्ययनं कृतवन्तः ते जानन्ति स्युः यत् पीतप्रतिबद्धवत्साम् इति प्रथमं द्वितीयं श्लोके इति अस्ति। यथा प्रभाते वत्सः प्रथममेव कार्यं सा करोति यत् सा वत्सं दुग्धपानं कारयति। यथा दुग्धपानान् अनन्तरं सः वत्सः प्रतिबद्धः भवति। अनन्तरं नन्दिनी वनं गच्छति या किमपि कार्यमस्ति चेत् सा करोति, परन्तु प्रथमं कार्यं तस्याः किम् आसीत्, यत् वत्सं दुग्धपानम् इति। प्रश्नवेन
क्षीराभिषन्दनेन अभिषन्दनेन अभिषिञ्चनेन भुवं भूमिम् अभिवर्षन्ति सिञ्चति कुण्डोध्नि कुण्डतुल्यम् उदः यस्याः सा उदः in English is called udder, the स्तन्य प्रदेशः वनात् आववृते वनात् प्रत्यागता आजगाम एतस्मिन् सन्देहः अस्ति वा अस्तु वाक्यविश्लेषणं पश्यामः क्रियापदम् आववृते अस्माभिः अध्याह्रियते विभक्ति प्रथमा सा इति अपि अस्माभिः अध्याह्रियते कुण्डोध्नि अभिवर्षन्ति अभिवर्षन्ति ध्यानेन पश्यन्तु अत्र इति शत्रान्त शब्दः अस्ति अभिवर्षन्ति अभिवर्षत् इति प्रातिपदिकं स्त्रीलिङ्ग शब्द द्वितीया भुवं तृतीया पोषणेन मेध्येन वत्सालोकप्रवर्तिना प्रस्नवेन पंचमी अवभृतात् वनात् वनात् इति अस्माभिः अध्याह्रियते अव्ययम् अपि सो वनात् आववृते इति श्लोके तस्य आवृत्तिः भवति इदानीम् अन्वयं पश्यामः चित्रं माध्यमेन पश्यामः एकवारम् आववृते का आववृते सा इत्युक्ते प्रथमं पदम् अस्माभिः यत् अध्याह्रियते सा आववृते सा कीदृशी सा कुण्डोध्नि यस्याः उदः कुण्डम् इव अस्ति सा पुनः अत्र कुण्डोध्नि सा वनात् प्रत्यागता पुनः पोषणेन अवभृतात् अपि अत्र मेध्येन प्रस्नवेन भुवम् अभिवर्षन्ति वनात् प्रत्यागता इति आकांक्षाक्रमः वयं पश्यामः आववृते इति अस्माभिः क्रियापदं स्वीक्रियते का आववृते सा कामधेनुः नन्दिनी कीदृशी धेनुः कुण्डोध्नि पुनः कीदृशी अभिवर्षन्ति काम अभिवर्षन्ति भुवम् अभिवर्षन्ति सिञ्चति केन भुवम् अभिवर्षन्ति प्रस्नवेन प्रस्नवेन क्षीरेण कीदृशेन प्रस्नवेन पोषणेन किंचित् उष्णेन क्षीरेण पुनः कीदृशेन प्रस्नवेन वत्सालोकप्रवर्तिना प्रस्नवेन तस्य प्रस्रवः यथा वत्सं पश्यति तस्मिन्नेव समये आरम्भः अभवत् पुनः कीदृशेन प्रस्नवेन मेध्येन कस्मात् कस्य अपेक्षया अत्र तुलना क्रियते अवभृतात् अपि प्रस्नवेन अवभृतात् अपि मेध्येन पवित्रेण क्षीरेण भुवम् अभिवर्षन्ति सा नन्दिनी वनात् प्रत्यागता अन्वयं पश्यामः अवभृतात् अपि मेध्येन वत्सालोकप्रवर्तिना पोषणेन प्रस्नवेन भुवम् अभिवर्षन्ति कुण्डोध्नि वनात् आववृते अवगम्यते वा जी एक टाइपो है निकुंज जी इसमें कीदृशी धेनुः कुण्डोध्नि जी धन्यवादः महोदय What is the meaning of avavrute? Gone. वनात् प्रत्यागता आजगाम came back. So we studied this particular padam in the previous classes. Avvrute. Ang iti upsargena sah vrut iti dhatoh lit lakare prayogah. So when we say vartate, right, is like bhavati, like asti, vartate. But when you are using upasarga called a or ang,
it becomes pratyagatam, coming. व्याकरणंशाः समासश्च भुवम् ऊकारान्तः भू शब्दः स्त्रीलिंग शब्द द्वितीया एकवचनं भुवम् कोष्णेन तत्र कुसमासः अस्ति कु इत्युक्ते ईषत् उष्णं कोष्णम् अत्रस्य कु इति वर्णस्य को इति आदेशः भवति कुसमासः अकारान्तः नपुंसकलिंग शब्द तृतीया एकवचनम् तत्र पश्यतु तृतीया विभक्तौ अस्ति चेत् तृतीया विभक्तेः यत्किमपि पदमस्ति तस्य अपि विशेषणत्वेन आगच्छति वत्सालोकप्रवर्तिना वत्स्यस्य आलोकः वत्सालोकः आलोकः इत्युक्ते दर्शनं वत्सस्य आलोकः वत्सालोकः षष्ठी तत्पुरुषसमासः वत्सालोकेन प्रवर्तितुं शीलम् अस्य इति वत्सालोकप्रवर्ति प्रवर्तिन् इति प्रातिपदिकं भवति this particular word is a visheshana of a prasnava and accordingly it has been taken as a pullinga shabda prasnava vatsaloka pravartina because we have it in our mind that how a pullinga shabda can define a particular cow having the milk flowing. So because this is an adjective of prasnava kshiram vatsyasya alokah एकनिमिषं शीलम् अर्थं character is it abhyasah अभ्यासः ha practice okay practice यदा यदा सा स्वस्य वत्सं पश्यति तस्मिन्नेव समये तस्य पश्यति तत्समये तस्मिन्नेव समये तस्य उधा इति प्रसवः भवति. This is not one time or twice maybe, or maybe she has that habit or a constant, it is happening on a constant basis. Anytime she sees anytime, yes, exactly. Kundodhni kundam iva udaha yasyaha sa udhas iti napumsaklinga shabda udhas pratipadikam बहुव्रीहि समासः ईकारांत स्त्रीलिंग शब्द प्रथमा एकवचन उधस उधस इति प्रातिपदिकम ऊधस मेध्येन अकारांत पुल्लिंग तृतीया विभक्तौ एकवचने मेध्यते इति पवित्रं करोति इति अनेन इति मेध इति धातोः यत् प्रत्यय अवभृतात् अव इति उपसर्ग तेन सा भृङ् भरणे इति धातोः टु नरिश प्लस कथन इति कश्चित् प्रत्ययः अस्ति कृदन्तरूप स्वरूपम् अस्ति अत्र अकारान्तः पुल्लिंग पंचमी एकवचनम्. So here it is a comparison between avabhruthat and shira api avyayam prasnavena अकारांत पुल्लिंग तृतीया विभक्ति एकवचन प्रश्नवः इति शब्द इति प्रश्नव इति शब्दः प्रातिपदिकम् तस्य व्युत्पत्ति का प्र इति उपसर्ग स्नु इति धातोः अप इति कश्चित् प्रत्ययः प्र स्नु अप अभिवर्षन्ति अभि उपसर्गेण सह वृष सेचने इति धातोः शत्रु प्रत्ययः अभिवर्षत् इति प्रातिपदिकम् अनन्तरं स्त्री प्रत्ययः तकारान्तः स्त्री प्रथमा एकवचनम्. एतस्मिन् कोऽपि सन्देहः अस्ति वा किमपि वक्तुम् इच्छति वा प्रष्टुम् इच्छति वा? ईषद् उष्णम् इत्यर्थे ईषद् किञ्चित् उष्णं किञ्चित् उष्णं किञ्चित् कुसमास तस्य अर्थः तु something is bad, but here also it has been taken in that sense. Kusamasa isat ushnam. धन्यवाद.
Also, in general term, usamasa is used to denote something, a bad characteristics, but here it is used to describe koshnam, like a little bit, so what is said, little bit tepid. अत्र पश्यतु कुण्डम् इत्यस्य अर्थाः अपि समानान्तरशब्दाः अमरकोशे दीयन्ते। पीठरः, स्थाली, उखा, स्थाली यथा वयं स्थालिका वदामः तादृशं पीठरः अपि स्थाली। पूतं, पवित्रं, मेध्यम् इति अपि समानार्थकः शब्दाः। ऊदः, आपीनं समानान्तरशब्दाः। दीक्षा अन्ते अवभृतः, सो दीक्षा अन्ते किमपि भवति, दीक्षान्तः किमपि समाप्तं भवति, पूजा कार्यम् अथवा हवनयाग होमयागं, तस्य अन्ते यत् अथवा अवभृतात् स्नानं क्रियते इति अवभृतम् इति वक्तम्। अस्मिन् श्लोके सन्देहः अस्ति वा? किमपि अवगन्तुम् इच्छति वा? न महोदय। साधारणरीत्या इदानीं श्लोकाः किञ्चित् सरलाः एव भवन्ति। द्विवारं येन एतावत्पर्यन्तं न उक्तं, कृपया एकवारं द्विवारं श्लोकस्य पारायणं कुर्वन्तु। वक्तुम् इच्छति वा केवूर् महोदय? भुवं कोष्णेन कुण्डोऽग्नि मेध्येनावभृतादपि प्रश्नवेनाभिवर्षन्ति वत्सालोकप्रवर्तिना। संस्कृत न एने महोदया वा न जाने। मम नाम अंजना महोदय। तर्हि वीडियो उद्घाट्य एकवारं वदतु। अस्तु। अहं दृश्यामि। वयं द्रष्टुं शक्नुमः, चिन्ता मास्तु। अस्तु। भुवं कोष्णेन कुण्डोऽग्नि मध्येन कुण्डोऽध्नि। ओके, भुवं कोष्णेन कुण्डोऽध्नि मध्येनावभृतादपि। ध्यानेन पश्यन्तु किं लिखितमस्ति अत्र। मध्ये अस्ति वा मेध्ये अस्ति वा? मेध्ये, मेध्येनावभृतादपि। एकवारं क्षम्यताम्, एकवारं पुनः पठामि। वदतु। भुवं कोष्णेन कुण्डोऽध्नि मेध्ये, ओके, मेध्येनावभृतादपि प्रश्नवेनाभिवर्षन्ति वत्सालोकप्रवर्तिना। अहं वदामि एकवारं। सुब्बाराव महोदय वदतु। नमस्कारः। नमस्कारः। भुवं कोष्णेन कुण्डोऽध्नि मेध्यो नावभृतादपि। मेध्ये। भुवं कोष्णेन कुण्डोऽध्नि मेध्येनावभृतादपि प्रश्नवेनाभिवर्षन्ति वत्सालोकप्रवर्तिना। उत्तमम्। भवानी भगिनी वक्तुमिच्छति वा? हरि ओम् महोदय। हरि ओम् महोदय। क्षम्यतां, विलम्बेन योजितवती। भुवं कोष्णेन कुण्डोऽध्नि मेध्येनावभूतादपि प्रश्नवेनाभिवर्षन्ति वत्सालोकप्रवर्तिना। अद्यापि बहुभिः जनैः उक्तं यत् भुवं कोष्णेन। किं वक्तव्यं? भुवं कोष्णेन।
भुवं कोष्णेन। तो हि अनुस्वारस्य परे कवर्गस्य वर्णः अस्ति खलु, तर्हि कवर्गस्य वर्णस्य पञ्चमवर्णः भुवं कोष्णेन। विकल्पः विकल्पे अस्ति किल? विकल्पेन वदामः, विकल्पेन लिखामः, परन्तु यदा वदामः चेत् निश्चयेन उच्चारणं कर्तव्यम् इति मे नित्यं मतिः। भवति, नित्यं मे भवति। मतिः। हा। अस्तु महोदय, क्षम्यताम्। न क्षमां न याच्यताम्। We are all studying together. अवगमनं, With you, I am also studying, and these type of things are like inbuilt in me. अस्तु अस्तु। So I just request everyone to follow this. यदा अहं पठन्ति चेत् वयं न लेखितुं समये तु तत्र तादृशं तस्य वयं तादृशम् एव वयं लिखामः, परन्तु यतोहि मकारस्य अनुस्वारः भवति, तदपि पञ्चमवर्णम् इति अभ्यासेनैव भवति, अभ्यासेनैव भवति खलु। आं महोदय, धन्यवादः धन्यवादः। वयं वारं वारम् अभ्यासं कुर्मः। भवती तो गीतापाठं करोति प्रतिदिनं, तर्हि निश्चयेन गीतायां बहवः श्लोकाः सन्ति। तस्मिन् यदा उच्चारणसमये वयं वक्तुं शक्नुमः। You just be alert while we are speaking this, although we know that it is the bhuvam only, but when it is combining with any other vargiya vyanjana, then you have to keep in mind that the ucharana will be as per the panchama varna of the vargiya vyanjana. And if it is not the panchama varna, yakara vakara asti, तर्हि अनुनासिक यकार वकारयोः उच्चारणं भवति, ऐञ् औ इति। अस्तु, 85 श्लोकः शुभः। यथा सा आश्रमम् आगच्छति तस्मिन् एव समये तस्याः पादयोः अधोभागे, न पादयोः न वक्तव्यं, पादानाम् अधोभागे यत् रजकणानि सन्ति ते खुरैः उद्गच्छन्ति। तैः उद्गतेः रजकणैः समीपस्थः दिलीपः तस्य गात्रम् इत्युक्ते शरीरं, ते रजकणाः शरीरस्य उपरि तिष्ठन्ति। तैः रजकणैः एव दिलीपस्य स्नानम् अभवत् इति अस्मिन् श्लोके तस्य वर्णनमस्ति। सः स्नानं रजकणैः यदा स्नानं भवति चेत् कथं स्नानम् इति आसीत् इति अपि अत्र वर्णितमस्ति। तीर्थाभिषेकजां शुद्धिं, यथा तीर्थस्य स्नानम् अथवा तीर्थे यदा वयं स्नानं कुर्मः, तीर्थस्नाने गंगायाम् अथवा यमुनायां वा यत्किमपि नद्यां कस्यामपि नद्यां स्नानं कुर्मः, अथवा मन्दिरे यत् वयं प्राप्नुमः तत् तीर्थं वयं स्वीकृत्य शिरसि स्थापयामः। अनेन अस्माकं शुद्धिः भवति इति मन्यते। तीर्थस्य स्नानेन तर्हि अस्माकं शुद्धिः भवति। तादृशीं शुद्धिं रजकणैः स्नानेन आदधाना इत्युक्ते कुर्वाणा नन्दिनी वनात् प्रत्यागता इति अर्थः। सामान्यरूपेण इति सरल अर्थः भवति।
यथा सा नन्दिनी वनात् प्रत्यागता तस्मिन् समये तस्याः पादानां अधोभागे स्थितानि रजकणानि खुरैः उद्गतिः तैः रजकणैः अन्तिकात् अथवा अन्तिकात् इत्युक्ते समीपस्थः महिक्षितः इत्युक्ते दिलीपः तस्य गात्रं शरीरं स्पर्शं कुर्वद्भिः तीर्थाभिषेकजां शुद्धिं यथा तीर्थस्नाने स्नानं तस्य अभिषेकनं तीर्थस्य अभिषन्दनं यदा वयं कुर्मः तेन पवित्रं भवामः तादृशम् एव शुद्धिं सा कुर्वाणा नन्दिनी कुर्वाणा वनात् प्रत्यागता. So as she was coming back and she was running towards her calf, the dust of the ground which was uplifted by her hoofs, and by that dust fallen upon the Dilipa who was standing nearby, and by this snanam, or by just falling of the dust particles on Dilipa, it is said that it is equal to the tirtha snanam or tirthasya abhishechanam. यदा तीर्थस्य अभिषेचनं शुद्धिं प्रददाति तादृशम् एव अस्य धूलिकणस्य स्नानम् एव दिलीपं शुद्धिं प्रदाति. अनेन तस्य तादृशी कुर्वाणा नन्दिनी वनात् प्रत्यागता. श्लोकस्य अर्थः अवगम्यते वा? I have tried to be little bit explain. If I want, can go on deeper. Padachedah rajakanaihi kurodhutaihi sprushadbhihi gatram antikat tirthabhishekajam shuddhim adadhana mahikshitah. Rajakanaihi kurodhutaihi sprushadbhihi gatram अंतिकात् तीर्थाभिषेकजां शुद्धिम् आदधाना महीक्षितः. अस्तु, इदानीं सन्धि विषये कोऽपि कापि वदति वा? दक्षा भगिनी किमर्थं तूष्णीं स्थितवती अस्ति? वदतु. कणैः विसर्ग कणैः तृतीया विभक्ति अस्ति. विसर्ग संधि का रजकणैः उपद्मानीय उपद्मानीय संधि बराबर. विसर्गस्य अन्य कोऽपि मा वदतु कृपया. सा मूल्य रजकर्णैः कर्णैः कुरोद्धुतैः पुनः उद्धतेः अनन्तरम् उद्धतेः विसर्गस्य सकारादेश भवति. कुत्र? कुरोद्धुतैः विसर्ग एव नास्ति. कुतः विसर्ग आगच्छति? नहीं कुरोद्धुतैः में विसर्ग कहाँ से आया? जस्व संधि भवति. नहीं, ये एक समस्त पदम है, उसके अंदर में तो संधि हुई है. आपको याद है तो ठीक है, नहीं तो हम लोग दूसरा पद पकड़ते हैं. पूरा उद्धुतैहि क्या हो सकता है? आप समझिए, अकार है और उकार है. क्या है?
वो गुणसन्धि भवति। हा तो वदतु खुर उद्धृतैः उकारस्य कुर उद्धृतैः। हा तो ये या गुणसन्धि हुई अकार गुणसन्धि उकारयोः मध्ये गुणसन्धि अभवत्। इदानीं खुरोद्धृतैः अधिकं स्पृशद्भिः अनयोः मध्ये सकारादेश भवति। विसर्गेण सकारादेश भवति विकल्पेन भवति खुरोद्धृतैः स्पृशद्भिः। अनन्तरं स्पृशद्भिः गात्रम्। स्पृशद्भिः विसर्गस्य रेफादेश भवति। उत्तमं। गात्रम् अन्तिकात् केवलं मेलनं भवति। अनन्तरं तीर्थाभिषेकजाम्। तीर्थः तीर्थः If you say tirtha, it will become a visarga. तीर्थाभिषेकजाम्। पुनः एकवारं पश्यतु, ध्यानेन पश्यतु। तीर्थ अभिषेक, तीर्थ अभिषेक वदतु इदानीं। हाँ, तीर्थाभिषेकजाम् शुद्धिम् आदधाना महीक्षितः। अनयोः मध्ये सन्धि नास्ति। अस्तु। रजः कणैः, अत्रापि किञ्चित् अत्र विसर्गः भवेत्। रजः कणैः खुरोद्धृतैः विसर्गस्य जीवामूल्य। हाँ, रजकणैः खुरोद्धृतैः विसर्गस्य जिह्वामूलीयः स्पृशद्भिः गात्रं विसर्गस्य रेफादेशः। अनन्तरं खुरोद्धृतैः स्पृशद्भिः अस्ति। अनन्तरं विकल्पेन सकारादेशः भवति इति मया न लिखितम्, अहं स्थापयिष्यामि। महोदय, हाँ वदतु। तीर्थाभिषेकजां शुद्धिं तीर्थ अभिषेकजाम् अनुस्वारसन्धि भवति वा? आम्, अनुस्वारसन्धि साधारणरीत्या वयं न वदामः, यतोहि सर्वेषु श्लोकेषु अनुस्वारसन्धिः भवति एव। अनेन इति सामान्यसन्धिः अनेन न वयं वदामः। अस्तु अस्तु अस्तु, धन्यवादः। यदा परीक्षार्थे यत् वयं पठामः तस्मिन् समये निश्चयेन लेखितव्यम्। अस्तु, अन्य समये स्थापयिष्यामि। अत्र तीर्थाधिकम् अभिषेकजां वा तीर्थाधिकम् अभिषेकजाम्? तीर्थ अधिकम् अभिषेक, तीर्थस्य अभिषेकम्। अकारः मेलनेन सवर्णदीर्घसन्धि। दीर्घसन्धि भवति। सवर्णदीर्घसन्धि तु जानामि, परन्तु तीर्थस्य अभिषेकः, तीर्थस्य अभिषेकः। इदानीं अर्थः स्पष्टः भवति। अर्थं तु स्पष्टं। परन्तु यदा तीर्थः भवति तर्हि अर्थः न भवति। तीर्थस्य अभिषेकः। अन्ये तीर्थ इति अन्यैः उक्तम्, अतः न तीर्थः नास्ति, तीर्थः मया अस्तु, सामान्यार्थं पश्यामः। नन्दिन्याः पादानां खुरैः पादविक्षेपैः उत्क्षिप्ता उपरि उद्गताः धूलिकणाः समीपे विद्यमानस्थ दिलीपस्य शरीरं स्पृष्टवन्तः। यथा तीर्थाभिषेकेन शरीरस्य शुद्धिः भवति, तथैव नन्दिन्याः पादधूलिभिः स्पृष्टं दिलीपस्य शरीरम् अपि शुद्धं जातम्।
Evam Shuddham Kurvana Nandini Vanat Pratyagata. So we are continuing the Adhyahar of Avavrute Vanat. Yada Nandini Dhenuhu Kananat Vanat Ajagama Tada Tasyaha Shapaihi Khuraihi Dhulinam Lavaha Ityukte Kanaha Uttapitaha Yatha Tirthabhishekena Shuddhir Tathaiva Samipe Vartamanasya Rajnyah Dilipasya Gatram Sparshantah Te Dhuli Kanaha Tam Apavayan. Pavayati Apavayan. Lang lakare Bhuvachan. English Angla Bhashayam. Imparting to the king the sanctity that arises from ablutions in holy stream, Tirthabhishekajam, by bathing in the holy water like Ganga or Yamuna, Saraswati, whatever, by means of the particles of dust raised by her hoofs and coming from near in contact with his body. As he was standing near, as both Vasishtha and Dilipa were discussing, and just Nandini passed by Dilipaha. So while she was passing, dust particles were raised by the hoofs and like they were showered upon Dilipa. Now what is Sushanam? What does it indicate? The first indication was given that as soon as Vasishtha was discussing about her, Nandini, that you keep her in the place of Surabhihi and then you do the Aradhana. Tasvinneva samaye sa vanat pratyagata. So satsat pratyagachati. साथ उसका साथ में प्रादुर्भाव हुआ, ऐसे हम बोल सकते हैं. सो कभी कभी जब किसी के बारे में हम लोग बात करते हैं तो वो यदि साक्षात हमारे समक्ष आ जाता है तो हम लोग बोलते हैं कि 100 साल के आप होंगे, 100 साल जियोगे आप, कभी आप ही की बात हो रही. ये शुभ शकुन बना दिखाते हैं कि ये सब आपका काम शुद्ध भाव से आपका काम निश्चय ही होने वाला है. सबसे पहले नंदिनी का आना, और दूसरी बात जब वो जाती थी तब उसके जाने के बाद जो उसके रजकण थी, बाद उसकी धूल, गोरज जिसको बोलते हैं, बहुत पवित्र मानते हैं, उससे उनका स्नान, मतलब उसके ऊपर में, दिलीप के शरीर के ऊपर में पड़ी, तो गोरज के द्वारा स्नान भी उसका हो गया, तो ये भी पवित्र हो गया दिलीप. दूसरी बात, ये दूसरा इंडिकेशन कि उसका काम ये निश्चय ही कंप्लीट होगा. शुभ लक्षणा अस्ति. शुभ लक्षणा, शुभ शकुनानि अस्ति. खुरोद्धुतैः शफैः उत्थापितैः रजः कणैः धूलीनां कणैः, धूलीनां लवैः, लवः कणाः, अन्तिकात् समीपात् वर्तमानस्य, स्टैंडिंग नियर बाय, महीक्षितः दिलीपस्य, भूमिं क्षीयते इति महीक्षित. क्षीयते is like ruling over bhumi or the land. It's called nrupaha, bhumi, mahikshitah, mahikshit. Gatram, shariram, srushadbhihi, sparsham kurvadbhihi, tirthabhishekajam, tirthabhishekena utpannam, kshamanam, shuddhim, pavitratam, yatha. So this is a type of snanam that has been described in our dharma granthas. There are types of snana. So this is called Vayavya Snanam, which is done by putting the Goraja over the self to get oneself sanctified.
One snana is by water, is called Varuna Snana, and this is Vayavya Snana is by putting Goraja, is called Vayavya Snana or Snanu of Vayu, Pavanam. And one is called Agni Snanam. It's like putting the, what I say, ash भस्म से of जो the, स्नान करते हैं, हाँ, भस्म अग्नेय स्नान, स्नान। अग्नि स्नान, वो भस्म जब लगाते हैं उसको भी स्नान से पवित्र करते हैं. So these are 3 types of snan apart from the bathing is given in the Dharma Shastram. So by this we can get sanctified. Gatram shariram sprashadbihi sparsham kurvadbihi tirthabhishekajam tirthabhishekena utpannam shuddhim pavitratam adadhana kurvana नंदिनी वनात् आववृते धेनुः काननात् आजगाम. अध्याहारम् अस्माभिः क्रियते क्रियापदस्य आववृते. विभक्तिः प्रथमा विभक्तौ आदधाना नंदिनी. नंदिन्याः विशेषणम् अस्ति आदधाना, अस्माभिः अध्याह्रियते. द्वितीया शुद्धिं गात्रं तीर्थाभिषेकजाम. तृतीया रजकणैः स्पृशद्भिः खुरोद्धतैः. पंचमी अन्तिकात् वनात्. वनात् अपि अस्माभिः अध्याह्रियते. षष्ठी महीक्षितः. महीक्षितः. इदानीं पश्यन्तु आकांक्षाक्रमः आववृते. So avavृते came back. Who came back? So अत्र प्रथम प्रश्नः अस्ति कुतः आववृते? वनात्. का आववृते? नंदिनी धेनुः. कीदृशी नंदिनी? आदधाना कुर्वाणा. काम् आदधाना? शुद्धिं. कैः शुद्धिं आदधाना? रजः कणैः. कीदृशैः रजकणैः? खुरोद्धतैः. पुनः कीदृशैः? स्पृशद्भिः. किं स्पृशद्भिः? गात्रं स्पृशद्भिः. कस्य गात्रं? महीक्षितः. दिलीपस्य. कुत्र स्थितस्य महीक्षितः? अन्तिकात्, समीपस्थः. कीदृशीं शुद्धिम् आदधाना? तीर्थाभिषेकजां शुद्धिम् आदधाना. यथा तीर्थस्य अभिषेकम् अस्मान् शुद्धिं ददाति, अस्मभ्यः शुद्धिं ददाति, तादृशम् एव शुद्धिं दत्ता सा नंदिनी वनात् प्रत्यागता. अन्वयः खुरोद्धतैः रजः कणैः अन्तिकात् वर्तमानस्य महीक्षितः गात्रं स्पृशद्भिः तीर्थाभिषेकजां शुद्धिम् आदधाना नंदिनी वनात् आववृते. अत्र केचन विशेषविषयः लिखितमस्ति. कणाः इत्यस्य समानार्थकशब्दाः लवलेश कणा अणवः. So these are all synonyms of Rajakanaha. Now that snanam which I was telling, how many types of snanams? Agneyam bhasmana snanam avagahya tu varunam. Apo hi stheti cha brahmyam vayavyam goraja sritam. Ini manusmritehe iti uktamasti. Agneyam bhasmana snanam avagahya tu varunam. Apo hi stheti cha brahmyam vayavyam goraja sritam. Agneyam, after cleaning legs and hands, marking with bhasma without mixing water all parts of the body. So you apply bhasma to all parts of the body. So you don't have to mix any water in it, just the bhasma. Now varunam, a good bath in the water
or an own house with pure water. Since the deity of the water is Varuna, it's called Varuna Snanam. Now, Brahmam, with Vedic mantras, sprinkling water into the legs, hands, and heart. It's called Brahma Snanam. Vayavyam, having bath by way of sprinkling of Gorajaha. It's called Gorajaha. It's called Vayu Snanam api bhavati, Vayavyam api bhavati. अस्तु, एतस्मिन् सन्देहाः सन्ति वा? न महोदय। व्याकरणंशाः पश्यामः। रजः कणैः, रजसां कणाः, तैः रजकणैः। षष्ठी तत्पुरुषः समासः। उकारान्तः पुल्लिङ्ग तृतीया बहुवचनम्। खुरोद्धुतैः, खुरैः उद्भूताः, उद्धुताः, तैः खुरोद्धुतैः तृतीया तत्पुरुषः. So again it has been broken into these two parts. Uddhutah, the uda and dhunya iti dhatoh, dhunya company dhatoh, kata pratyaya, dhutah. लटि लट लकारे तस्य रूपं भवति धुनोति धुनुते. उभयपदी धातु अस्ति धुनोति धुनुते. धुन्य कंपने. So when you are using ut iti upsarga, just keep it in mind that it's always going upwards. Uddayanam, going upwards. Akaranta pullinga tritiya bahuvachanam. स्पृशद्भिः, स्पृश स्पर्शने इति धातुः शत्रुप्रत्यय रूपम्. तकारान्त स्पृशद् शब्दः पुल्लिंग तृतीया बहुवचनम्. गात्रम् अकारान्त नपुंसकलिंग गात्र शब्द द्वितीया एकवचनम्. अन्तिकात्, अन्तः सामीप्येन विद्यते अस्य इति तद्धितान्त शब्दः. सो जिसका अंत समीप से दिखता है और जो आप उसको अंदर से देख सकते हैं, नजदीक से देख सकते हैं, वो अंतिकात्. अंत अधिकम ठन इति कश्चित् प्रत्यय अस्ति. अंतिका इति शब्दः से प्रातिपदिकं भवति. तस्मात् अकारान्त पुल्लिंग अंतिक शब्दः पंचमी एकवचनम्. तीर्थाभिषेकजाम्, तीर्थाभिषेकः, तीर्थस्य अभिषेकः षष्ठी तत्पुरुषः. तीर्थाभिषेकजाम्, तीर्थाभिषेकात् जाता तीर्थाभिषेकजा. So which is being born out of the तीर्थाभिषेकम, तीर्थस्य अभिषेकम. So the Shuddhim is being born out of the तीर्थस्नानम, अभिषेकम. ताम उपपद समासः. आकारांत स्त्री द्वितीया एकवचनम्. शुद्धिम इकारांत स्त्रीलिंग द्वितीया एकवचनम्. शुद्ध धातोः क्तिन् प्रत्ययः. आदधाना, आंग इति धातोः, आंग इति उपसर्गेण सह दुधाई धारण पोषणयोः इति धातोः शानच् प्रत्ययः भवति. आकारांत स्त्री प्रथमा एकवचनम्. धत्ते दधाति इति धातुः इति रूपं भवति. महीक्षितः, महीं क्षीयते इति भैक्षित् यस्तस्य. क्षीयन्ते, क्षीयते इति अस्य अर्थः भवति नृपः अपि भवति. महीक्षितः अनन्तरं य भूमिं निवसति इति अपि भवति. तकारांत पुल्लिंग षष्ठी एकवचन उपपद समास. अनंतरम कृतवृत्तिः. मही इज द अर्थ, शी इज टू रूल. अनंतरम क्विप इति प्रत्ययः. अनंतरम तस्य तुगागम भवति. तकारस्य आगमः. So these are some basic and advanced grammar rules. So if it is not understood, no need to go beyond that. Just keep it in mind that it is like this. There are so many derivations of Krudanta and Tadhitas which we don't know as of now. So if you go on explaining now, you will find it very boring.
because you need to understand what is preceding to that. So just because if I start you teaching Krudanta, so Krudantas, for example, Khaya Pratyaya, Tavatu Pratyaya, Kata Pratyaya. So you need to understand first that it's Sangya Prakranam, right? It's Sangya Prakranam, then apart from that, after that, Ardha Dhatuk and Sarva Dhatuk Prakranaha. So which are Sarva Dhatuk Lakara, then you need to have a Shit, what is Shit and what is Ting Pratyaya. So gradually, if you know all this and then come to this, it will be easier for you to understand. If I just say Mahim Shyate, and like say Kamadhuk, like Kamadhuk, how does it come from Kamadhuk and Kamadukha? How does it come? So the Dhati iti Kamadhuk. So gradually we will come one by one, step by step. So at this juncture, if you don't understand, just ask, just keep it in mind or just write it down somewhere that it is thus. When we'll go in some advanced classes, we'll definitely come back to that. So like this chord is a quick pratyaya. It doesn't change anything. It doesn't change the rupa of the, it is just to convert a dhatu, kriyapadam, to a krudanta rupam. So namapadam. So it doesn't do anything, doesn't change anything. When you are writing a quick pratyaya, so pakarasya it sangya bhavati, kakarasya it sangya bhavati, and vakara api it sangya bhavati. So not it sangya, but it's lopa bhavati. So nothing of it stands. But because there was a pratyaya in it, and it converts dhatu into a krudanta. You don't change the, you don't see the changing, like change in the rupam, but there is the dhatu has been converted to the krudanta form. Okay. Asmin shloke sandeha अस्ति वा एकवारं तस्य पुनः किं भवान् किम् आदधान कुर्वाणा कुर्वाण कुर्वती गच्छति कुर्वती और कुर्वाणा उभयपदी धातु अस्ति रजः कणैः कुरोद्धुतैः स्पृशद्भिर्गात्रमन्तिकात् तीर्थाभिषेकजां शुद्धिम् आदधाना महीक्षितः। अस्तु, अनन्तरं श्लोकं पश्यामः, अग्रिमं श्लोकं पश्यामः। षडाशीतिः श्लोकः, षडाशीतितमः श्लोकः। कुलगुरोः पुनरपि दिलीपम् आज्ञां ददाति। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोदितिः याज्यमाशंसिता वन्ध्य प्रार्थनं पुनरब्रवीत्। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यमाशंसिता वन्ध्य प्रार्थनं पुनरब्रवीत्। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः, निमित्तज्ञः तपोनिधिः याज्यम् आशंसिता अवन्ध्य प्रार्थनं पुनरब्रवीत्। पदच्छेदं पश्यतु। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञः तपोनिधिः याज्यम् आशंसितावन्ध्य प्रार्थनम् इति समस्तपदमस्ति। पुनः अब्रवीत्। सन्धि विषये कोऽपि वदति वा? अहं प्रयत्नं वदामि वा? सत्यामूर्ति भगिनी वदतु। तां पुण्यदर्शनं दृष्ट्वा निमित्तज्ञः तपोनिधिः विसर्गस्य सकारादेशः। उत्तमम्।
याज्यमाशंसितावन्ध्यात् So yajyam is a separate word. याज्यम Yajyam is a separate word. अशंसितावन्ध्य प्रार्थनम. Ashansita avandhyam. Avandhya. So savarna dirgha sandhi. Ashansita. Ashamsita avandhya savarna dirgha sandhi. And punaha abravit visargasya repadeshah. Uttama. यथा सामान्यरीत्या वदतु भगिनि. We ignore the other sandhi. Storm. Anuswar Sankhri. We don't ignore, but now that we are studying for a very long time, almost a year, so we understand that it is there. Now I will ask you one question. Punaha and Abravi. साधारण रीत्या किम अस्य नियमः अस्ति? अकारः अनन्तरं विसर्गः भवति, अनन्तरं पुनः ह्रस्व अकारः भवति. तर्हि किं वक्तव्यं, किं भवितव्यम् अत्र? Yeah, that will be different. Son. No, ukarant with abra. So. What sandhi will it be? Visarga sandhi. But Sri, अत्र अकारस्य अनन्तरं ह्रस्व अकारस्य अनन्तरं विसर्ग अस्ति, पुनः ह्रस्व अकार अस्ति, अत्रापि अस्ति. परन्तु अत्र पूर्वरूपसन्धिः न भवत्, विसर्गस्य उत्वं गुणादेशः अपि न जातः. न भवति. अत्र अव्ययम् अस्ति चेत् यथा पुनः इति अव्ययम् अस्ति, तत्र इति विसर्गस्य उत्वं गुण न भवेत्, परन्तु रेफादेशः भवति. This is a exemption of this rule. But when we say punah punaha, so it will be punah punaha visargasya upadmaniyah. निमित्तज्ञः तपोनिधिः विसर्गस्य सकारादेशः, पुनः अधिकम् अब्रवीत् विसर्गस्य रेफादेशः. अत्र स किं वदति? वसिष्ठः निमित्तज्ञः. निमित्तज्ञः इत्युक्ते निमित्तं जानाति, शकुनं जानाति, सः निमित्तज्ञः. शुभशकुनम् अस्ति वा अशुभं किञ्चित् अस्ति, वयं सामान्यरीत्या जानीमः. यदा काकः किञ्चित् ध्वनिं करोति तर्हि शकुनम् अपशकुनं भवति, वा शृगालः वदन्ति वा ध्वनिं कुर्वन्ति, तस्मिन्नेव समये अशुभं समयः इति वयं जानीमः. तादृशं यस्य अस्माकं वामचक्षुः मध्ये स्फुरन् भवति, तर्हि वयं जानीमः यत् किञ्चित् शुभः वा अशुभः भवितुं शक्नोति इति निमित्तम् इति कथ्यते. So by taking the knowledge or the hint of what is happening around us, the person who knows that kind of thing, nimittam, they can tell what is going to happen and whether it will be a good or bad. Like we say omen in English, whether it is a good omen or bad omen. So Dilipa was a nimittajñah, and of course he was a taponidhihi. Tapaha eva nidhihi yasya saha. So which samas it will be? Bhavani Bhagini vadatu. Tapaha eva nidhihi yasya saha. अन्य कोऽपि मा वदतु कृपया. बहुव्रीहि समासः. उपपद नो, सामान्य रूपेण किं भवति अत्र? तपः एव निधि, अवधारणा पूर्वपद कर्मधारयः. अवधारण पूर्वपद कर्मधारयः. इदानीम् अन्य अपि एकं भवितुम् अर्हति. तपसां निधिः.
So Oh, tapaha akaraha. So he is like a minefield of a tapa. It can षष्ठी be तत्पुरुष अपि Shashti api वक्तुं bhavitum शक्यते वा? arhati, depending on the Yes. context you use, Ah. whether it is a karma dharaya or Shashti tatpurusha. अस्तु, धन्यवादः। अस्तु, शकुनज्ञः शकुनं जानाति इति शकुनज्ञः उपपदसमासः। उपपदसमासः। मुनिः वसिष्ठः आगतां नन्दिनीं दृष्ट्वा सफलमनोरथवन्त राजानं पुनः अपि कथितवान्। मया इति न उक्तं खलु, श्लोकस्य पारायणं न कृतवन्तः वा? मया कृतं। भवान् कृतवान्? तर्हि एकवारं कोऽपि वक्तुम् इच्छति चेत् वदन्तु। अहं प्रयत्नं करोमि। विजया भगिनी करोतु। तां पुण्यदर्शनां दृष्ट्वा निमित्तग्नस्तपोनिधिः याज्यमाशंसिता वन्ध्य प्रार्थनं पुनरब्रवीत्। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यमाशंसिता वन्ध्य प्रार्थनं पुनरब्रवीत्। तां पुण्यदर्शनां दृष्ट्वा पुण्यदर्शनां दृष्ट्वा तकारस्य पंचमवर्णः। तान् पुण्यदर्शनां not तान् because पवर्ग अस्ति चेत् पवर्गस्य पंचमवर्णः इस् मकार। दृष्ट्वा निमित्तग्नस्तपोनिधिः याज्यमाशंसिता वन्ध्य प्रार्थनं पुनरब्रवीत्। उत्तमम्। भवानी भगिनी वदति वा? आं महोदय। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यम् आशंसिता वन्द्य प्रार्थनं पुनरब्रवीत्। धन्यवादः। भवानी महोदय। महोदय, तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यमाशंसितवन्द्य प्रार्थनं पुनरब्रवीत्। उत्तमम्। अन्य कोऽपि वक्तुम् इच्छति वा? अहं वदामि। पूर्णिमा महोदय वदतु। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यमाशंसिता वन्ध्यं प्रार्थनं पुनरब्रवीत्। वच्चे मध्ये मध्ये अन्तर्जाल समस्या वर्तते, कृपया एकवारं पुनः वदतु। श्रूयते महोदय? न श्रूयते, न मध्ये मध्ये कर्तनं जातम्। एकवारं पुनः वदति वा? इदानीं वदतु। पुनः वदामि वा महोदय? एकवारं सम्यक् श्रूयते वा? वदतु एकवारम्। अस्तु। इदानीं श्रूयते खलु महोदय? मध्ये मध्ये कर्तनं जातं भवति। वदतु, अहं श्रोतुं शक्नोमि, वदतु। एकक्षणम्। अस्तु। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यमाशंसिता वन्द्या प्रार्थनं पुनरब्रवीत्। उत्तमम्। श्रूयते वा? आम् श्रुतम्। उत्तमं महोदय। अस्तु। तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यम् आशंसितं वन्ध्यं प्रार्थनं पुनरब्रवीत्। अत्र सः वसिष्ठः किं वदति? सः निमित्तज्ञः, शकुनं जानाति स्म कथं किं भविष्यति इति, स दृष्ट्वा एव वक्तुं शक्नोति। पुनः सः तपोनिधिः आसीत्। अनन्तरं
यथा सः नन्दिनीं पश्यति तस्याः दर्शनम् एव पुण्यशाली पुण्यं प्रदाति। तादृशी नन्दितीं यदा तौ पश्यतः दिलीपः वसिष्ठः तां पुण्यदर्शनां दृष्ट्वा इति इदानीं वसिष्ठः पश्यति अपि याज्यम् आशंसित वन्ध्य प्रार्थनम् इति दिलीपस्य विशेषणम् अस्ति। आशंसितम् इत्युक्ते किं? तत् कस्यापि मनसि कापि इच्छा अस्ति, अभिलाषा, मनोरथः अस्ति, तर्हि आशंसित अवन्ध्य निश्चयेन सफलः भविष्यति इति। प्रार्थना इत्युक्ते यस्य प्रार्थना अस्ति यत् मम मनोरथः निश्चयेन सफलो भविष्यति इति अर्थः। सो यस्य प्रार्थना अस्ति यत् मम मनोरथः सफलो भविष्यति, सफलो भवतु इति, तादृशं दिलीपं वसिष्ठः इत्युक्ते तपोनिधिः निमित्तज्ञः वदति। इदानीं पश्यतु, अत्र विशेषणानि पश्यन्तु। वसिष्ठस्य विशेषणानि सन्ति, निमित्तज्ञः, तपोनिधिः। इदानीं पुनः नन्दिन्याः विशेषणं तां पुण्यदर्शनाम्। इदानीं दिलीपस्य विशेषणं विशेषणद्वयं, याज्यम् आशंसित वन्ध्य प्रार्थनम्, विशेषणद्वयम्। अस्तु, पुनः अब्रवीत्, पुनः वसिष्ठः दिलीपम् अकथयत्। शकुनं मर्मविद वसिष्ठमुनिः तत्रागतां नन्दिनीं दृष्ट्वा सफलप्रार्थनावन्तं दिलीपं पुनरुवाच। मुनिः वसिष्ठः शकुनं जानाति स्म, अतः एव वनात् आगतां नन्दिनीम् अवलोक्य भवतः दिलीपस्य मनोरथः सफलः भविष्यति अथवा भवति इति पुनः अपि भणितवान्, कथितवान्, उक्तवान्। ओके, अवगन्तुं शक्यते वा? Seeing her of holy appearance, Punya Darshanam, the receptacle of the asceticism, the sage, Taponidhi, versed in reading omens, Nimittagnaha, again addressed him Punarabravit, the king, whose officiating priest he was, Yajyam. So, Vasishtha Yagam Karayati, but Yajyam is Yaga Kartum Yogyaha, the one who is capable of doing the Yaga. So he cannot do, everyone cannot do the Yaga, as he has already advised him to do the Seva of Nandini. It is like a Yaga only, like a Vratam. So he knows that Dileepa is Yajyam, so he can do the Yaga and the Seva or the Vrata Paridhanam. So accordingly, he advised him to do this type of Yaga. It is Seva. So, whose desire is to gain his object was not to be barren, was sure to be fulfilled. So, his prarthana will not be Vandhya, like he will be surely fulfilled. His desire of getting the putra or son will definitely be fulfilled. Nimitagnaha Shakunagnaha Nandini Seva Vishayasya Nivedan Samaye Eva Tasyaha Agamanam Shubha Suchakam Asti iti Vignapayati. Taponidhi Tapascharyanam Akaraha Vasishthaha. Akaraha is mine. Punya Darshanam Yasyaha Darshanameva Pavitram Bhavati Tam Punya Darshanam Drashtva Avalokya Yajyam Yagnam Karayitum Yogyaha Yajyaha
राजानं दिलीपं वदति। मुनिः वसिष्ठः याजकः अस्ति, सः कारयति, दिलीपं याजयति, परन्तु राज्ञः याजत्वं सूचयति। It is whether he is capable or not. It is saying. आशंसितावन्ध्य प्रार्थनम् अविफल मनोरथम दिलीपम मनोरथे अविफलम यस्य मनोरथः अविफला न भवति अवन्ध्यं न भवति तादृशं प्रार्थनां करोति स दिलीपः तम. So now I have further broken down the whole thing. आशंसितः यस्य इच्छा मनोरथः अस्ति, it's called आशंसितः. अवन्ध्यः सफलः, न वन्द्यः अवन्द्यः. प्रार्थनं प्रकर्षेण याचनं, सो याचना वारं वारं याचनां करोति, प्रार्थनां करोति. He wants to fulfill his desire desperately. पुनः भूयः अब्रवीत् उक्तवान्. तत्र अब्रवीत् इति दीयते क्रियापदम्, अतः तदपि अस्माभिः स्वीक्रियते. अब्रवीत् प्रथमा विभक्तौ निमित्तज्ञः तपोनिधिः. अत्र एते विशेषणे वसिष्ठस्य विशेषणे. द्वितीया तां पुण्यदर्शनां याज्यम् आशंसितावन्ध्य प्रार्थनम् अव्ययं पुनः दृष्ट्वा. Now अब्रवीत्, पुनः अब्रवीत्. कः अब्रवीत्? निमित्तज्ञः वसिष्ठः. कीदृशः निमित्तज्ञः? तपोनिधिः. किं कृत्वा? दृष्ट्वा. कां दृष्ट्वा? तां. ताम् इत्युक्ते नन्दिनीं. कीदृशीं तां? पुण्यदर्शनां. कम् अब्रवीत्? याज्यम्. कीदृशं याज्यम्? अशंसितावन्ध्य प्रार्थनम्. This is a quality of Dilipa. अन्वयः निमित्तज्ञः तपोनिधिः तां पुण्यदर्शनां दृष्ट्वा अशंसितावन्ध्य प्रार्थनं याज्यं पुनः अब्रवीत्. Understood? अवगन्तुं शक्यते वा? सन्देहः अस्ति चेत् पृच्छतु कृपया. व्याकरणंशाः पश्यामः. तां दकारान्त तत् शब्दः स्त्रीलिंग द्वितीया एकवचनं. पुण्यदर्शनां. पुण्यं दर्शनं यस्याः सा तां बहुव्रीहि समासः. पुण्यं दर्शनं यस्याः सा तां बहुव्रीहि समासः. आकारान्त स्त्रीलिंग द्वितीया एकवचनं. दृष्ट्वा दृशिर्प्रेक्षणे इति धातुः क्त्वा प्रत्ययः. अव्ययम्. So we generally say drush dhatuh, but this is the upadeshik rupa. Drashir preshare. So after this there will be an it sangya and drush will be avashishtam. Nimittajnyaha. Nimittani janati iti upapad samasah. Akarantah nimittajnya shabdah prathama ekvachanam pullinga. तपोनिधिः तपसां निधिः षष्ठी तत्पुरुषः और तपः एव निधिः यस्य स अवधारणा पूर्वपद कर्मधारयः और बहुव्रीहि. इकारांत पुल्लिंग प्रथमा एकवचनम्. अशंसितावन्ध्य प्रार्थनम्. So there are 2 to 3 words, 4 words are combined here. अवन्ध्यम् न वन्ध्यं नञ् तत्पुरुष समासः. अवन्ध्य प्रार्थनम्. अवन्ध्यं प्रार्थनं यस्य सः. अवन्ध्यं तत् प्रार्थनम्. So these are all. This is a bahuvrihi samasa and this is a karmadharaya samasa, right? So
we can split depending on the context. Both can be applicable. Whose prarthana is never gone avifala. यद्यपि विफलः न भवति, सर्वदा सफलो भवति इति सा प्रार्थनां करोति। आशंसितं यस्य मनोरथम् अस्ति, अवन्ध्य प्रार्थनं यस्य सः आशंसित वन्ध्य प्रार्थनः तं। बहुव्रीहि समास, उकारान्त पुल्लिंग द्वितीया एकवचनम्। Ashamsita, it is a person who is having some sort of ichha, manoratha. Avandhyam, avifalam. So vifalam, right? So not avifalam, vifalam is not safalam. So atra avandhyam is safalam. Yat prarthayati, yat manoratha safalo bhavishyati iti sa yasa prarthayati iti asansita vandhya prarthan iti shabda. याज्यम याजयितुम योग्यः, याज्यः तं कृतवृत्तिः। उकारान्त पुल्लिंग द्वितीया एकवचनम्। यज् धातुः णत् प्रत्ययः। पुनः अव्ययम् अब्रवीत् भृञ् वक्त्यायां वाचि इति धातुः कर्तरि लिट् लकारे प्रथम पुरुष एकवचन परस्मैपदी रूपम्। ब्रवीत् अब्रवीत् ब्रुई इति धातुः कर्तरि लीटी प्रथम पुरुष एकवचनं रूपम्। अस्तु, अस्मिन् श्लोके सन्देहः अस्ति वा? नास्ति महोदय। एतावत् पाठितेषु श्लोकेषु सन्देहाः स्युः चेत् प्रष्टव्याः। अभी तक पढ़ा हुए कोई श्लोक में कोई भी संदेह है तो आप पूछ सकते हैं। न। अस्तु तर्हि स्थगयामः। आगामी सप्ताहे कदाचित् कक्षा न भविष्यति, अहं यात्रायां भविष्यामि। यदा भविष्यति चेत् अहं सूचयिष्यामि। अस्तु, धन्यवादः। धन्यवादः। धन्यवादः।